श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रीवराहकवचम्। आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसङ्गीतं श्रीमुष्टं वेङ्कटाद्रिं च साळग्रामं च नैमिषं तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम् अष्टामे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसङ्गीतं श्रीमुष्टं वेङ्कटाद्रिं च साळग्रामं च नैमिषं तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम् अष्टामे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। श्रीसूतः। श्रीरुद्रमुखनिर्णीतमुरारिगुणसत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करं। श्रीपार्वती उवाच श्रीमुष्णेशस्य माहात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते श्रोतुं तद्देव माहात्म्यं तस्मात् वर्णय मे पुनः। श्रीशङ्करोवाच शृणु देवी प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते सर्वेषामेव तीर्थानां तीर्थराजोऽभिधीयते। नित्यपुष्करणी नाम्नि श्रीमुष्णेया च वर्तते जाताश्रमापहा पुण्या वराहश्रमवारिणा विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यदा खलु जाह्नवी विष्णोः सर्वाङ्गसम्भूता नित्यपुष्करणी शुभा महानदिसहस्रेण नित्यदा सङ्गता शुभा सकृत् स्नात्वा विमुक्ताघः सद्यो याति हरेः पदं तस्या आग्नेयभागे तु अश्वत्थच्छाययोदके स्नानं कृत्वा पिप्पलस्य कृत्वा चापि प्रदक्षिणं दृष्ट्वा श्वेतवराहं च मासमे